तस्याधिमूले भवद् भावबुद्ध्या सपर्यादि सेवाम् तृणान् कुर्वता भोक्तिमुक्ति प्रदन्तम् नमामीश्वरम् स गुरुं अनेका श्रुता तर्क्यलीलाविलासै विलासै न भास्वात् प्रभाव अहम् भावहीनम् प्रसन्ना राममेवाभिरामम् सदा सज्जनय सं तं सन्नमद्भि जनामो ददम् भक्तभद्र प्रदन्तं लमानेश्वरं अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवम् राममेवावतीर्णम् भवद्दर्शनात् सम्पुणीता प्रभोहम् नमामीश्वरम् सद्वरुम् सायिनाथम् श्री साईश कृपानिधेखिल नृणाम् सर्वार्थसिद्धि प्रभावमतुलम् सर्वभक्त्या शरणम् कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेशपादकमलाम् ज्ञान्यच्छरण्यम् मम साईरूपधरराधोत्तमम् भक्तकामविबुध द्रुमम् प्रभुम् माययोपहत चित्तशुद्धये चिन्तयाम्यमर्निशम् मुदा शरः प्रतिमम् प्रकाशम् कृपात पत्रम् तव सायिनाथ त्वदीय पादाब्ज्य समाश्रितानाम् स्वच्छायया तापपाकरोतु उपासनादैवत सायिनाथ स्तवैर्मयोपासनि नास्तु तस्वम् रमेन्मनोर्मे तव पार्थयुग्मे भृङ्गो यथाब्जे मकरन्द अनेक जन्मार्जित पाप संशयो भवेद्भवत्पाद सरोच दर्शनात् क्षमस्व सर्वान् अपराधपुञ्जकान् प्रसीद साई सद्गुरोदयानिधे श्री साईनाथ चरणामृत पूत चित्तास् तत्पाद सेव नरतः सततम् च भक्त्या संसारजन्यतौर्धगणीर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति भक्त्या यो नरस्तन्मना सदा सद्गुरु साईनाथस्य कृपापात्रम् भवे ध्रुवम् रुसो मम प्रियाम्बिका म सु बै रुषो तदुरुषायि मा मरी के रुषो पुसो न सुनबा मन भृजया पूष पुस न प्रियसो ये प्रेयसगे न्यास

न च भले गुरे सुजन साधुना पुसु भरेण गुरुसायि मा मजब

रुसो मन सरस्वती चपल चेतते हि रुसो रुसमपु दिशाखिला कठिन कालतो हि रुष रुष सकल विश्वहि महितु ब्रह्म गोलं रुष नदुरु